ओम वाक्यकारं वररुचिं भाष्यकारं पतंजलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। पाणिनीय व्याकरणस्य पाठे इतः पूर्वं संज्ञासूत्राणि कानिचन आलोचितानि। तत्र अन्तिमं सूत्रं येन विधिस्तदन्तस्य इत्यासीत्। तत्र तत्रैव तदन्तविधिः तदाधिविधिश्च इति द्वयमपि आलोचितम्। एवञ्च इतः परं यानि सूत्राणि आलोचनीयानि सन्ति तानि यद्यपि लघुसिद्धान्तकौमुद्याः अथवा वैयाकरणसिद्धान्तकौमुद्याः क्रमेण न वर्तन्ते, तानि सूत्राणि संज्ञासूत्राणि एव सन्ति। तानि सूत्राणि व्याकरणग्रन्थेषु लघुसिद्धान्तकौमुद्यां सामान्यतः यत्र यत्र उपयोगः भवति तत्र तत्र उपस्थाप्यन्ते। मया तानि सूत्राणि संगृहीतानि, एकत्र स्थापितानि, एवञ्च तेषाम् अग्रे यत्र यत्र आवश्यकं तत्र तत्र उपयोगः भवति इति एवं रूपेण चिन्तनं कृत्वा अयं क्रमः आश्रितः वर्तते। तत्र तदध्ययनार्थं पटलं प्रदर्शयामि तावत्। तत्र सर्वादौ यत् सूत्रम् आलोचनीयमस्ति तदस्ति वृद्धिरादैच् इति। अस्य सूत्रस्य इदं वैशिष्ट्यमस्ति यत् इदं सूत्रम् अस्य क्रमं यदि पश्यामः तर्हि इदं सूत्रम् अष्टाध्याय्यां प्रथमाध्याये प्रथमपादे प्रथमं सूत्रम् अर्थात् पाणिनिमुनिना सर्वादौ इदमेव सूत्रं लिखितमस्ति। माहेश्वरसूत्राणि पाणिनिना न रचितानि, तानि तु महेश्वरप्रसादात् लब्धानि, तस्मात् तद्विषये चिन्ता नास्ति। अत्र यद् अस्ति तत् एवं पाणिनिद्वारा रचितम् इदमेव प्रथमं सूत्रम्। तस्य पदच्छेदः आदौ कर्तव्यः। वृद्धिः आद् ऐच् इति एव। तत्र वृद्धिः इति यत् पदं वर्तते संज्ञा अस्ति। आद् ऐच् इति यत् वर्तते तत् एतद्द्वारा संज्ञिनः संज्ञा येषां भवति ते संज्ञिनः इति उच्यते। तस्मात् एते संज्ञिनः सन्ति। आद् इति किम्? तर्हि आत् वस्तुतः आद् इति दकारः नास्ति, स तु तकारः अस्ति। तपरकरणम् उच्चारणसौकर्यार्थम् आत् अत्र तेन दीर्घः आकारः गृह्यते इति एकम्। ऐच् इति वयं माहेश्वरसूत्राणि जानीमः। तत्र ए ओम् ऐ औच् इति सूत्राणि सन्ति। तत्र ऐच् इति प्रत्याहारः वर्तते। ऐ औच् इति पाणिनीयं सूत्रं तत्र ऐकारं गृहीत्वा चकारेण संयोज्य तत्र ऐच् इति प्रत्याहारः भवति। तेन ऐ औ इति एतौ द्वौ वर्णौ लभ्येते। तदा आ ऐ औ इति त्रयाणां वर्णानां वृद्धिः इति संज्ञा भवति इति सूत्रस्य अर्थः आयाति। तत्र इदमत्र एकम् अवधेयं यत् अत्र या संज्ञा वर्तते सा संज्ञा सर्वदैव किमपि नाम एव भवति। संज्ञा नाम एव भवति, तत्र विकल्पः नास्ति एव। अभिधानं नाम पदम् इति वा। परन्तु संज्ञा कस्य भवति? यथा घटः इति एकः शब्दः गृहीतः। घटः अत्र घटपदेन
घटः इति पदमस्ति, वयं तस्य उच्चारणं कुर्मः, शृणुमः इति व्यवहारः भवति। परन्तु तत्र यत् जलाहरणपात्रं स तु अर्थः वर्तते। जलाहरणपात्रम् अर्थः, तर्हि घटः अत्र यस्य उच्चारणं श्रवणं च भवति तत् पदं जलाहरणपात्रं यद्द्वारा जलादिकम् आनीयते पीयते स तु अर्थः। तत्र अयं लोके विद्यमानः अर्थः वर्तते, तस्य घटः इति संज्ञा वर्तते। इदं पदम् अस्ति, अयम् अर्थः वर्तते। अत्र वृद्धिः इति संज्ञा पदं तत्तु सर्वदैव भवत्येव। वृद्धिः एकं पदम्, एकः शब्दः संज्ञा भवति। कस्य संज्ञा इति चेत् आ ऐ औ इति एतेषाम्। अत्र संज्ञिनः अपि वर्णाः अथवा वर्णाः एव सन्ति अथवा शब्दाः एव सन्ति, शब्दस्वरूपम् अस्ति। तस्मात् अत्र संज्ञा अपि शब्दः, संज्ञिनः अपि शब्दः एव। तस्मात् वृद्धिः इति या संज्ञा वर्तते सा शब्दस्य संज्ञा वर्तते इति अत्र अवधेयम्। अधुना तु एतस्य तथा विशिष्य गुरुत्वं नास्ति, तस्मात् अधुना तस्य उपयोगः तथा न भवेत्। परन्तु यदा कदापि तद्विषये अग्रे गभीर आलोचनकाले इदमावश्यकं भवति, तस्मात् इदम् उल्लिख्यते। अग्रिमं सूत्रम् आदेङ् गुणः। इदमपि अष्टाध्याय्यां द्वितीयं सूत्रम्। तस्य पदच्छेदः अद् एङ् गुणः इति पदच्छेदः। अत्र अद् वस्तुतः तपरकरणं वर्तते। एङ् इति प्रत्याहारः वर्तते। एङ् प्रत्याहारः कथम् आगतः इति चेत् पाणिनेः सूत्राणि सन्ति। ए ओम् इति एकं सूत्रमस्ति। तत्र एकारम् आदाय ङकारेण योज्यते चेत् ओम् इति प्रत्याहारः निष्पद्यते। तस्मिन् प्रत्याहारे ए ओ इति एतत् वर्णद्वयम् अस्ति। अत् इति तपरकरणमेदस्ति। तपरस्तत्कालस्य इति सूत्रं वयं पठितवन्तः। तपरस्तत्कालस्य तेन किम् आयाति इति चेत् तपरस्तत्कालस्य तेन किम् आयाति, अयं यः अत् वर्तते सः ह्रस्वानाम् एव संज्ञा भवति। ह्रस्वानां षण्णां संज्ञा भवति। अर्थात् ये ह्रस्वाः अकाराः सन्ति ते एवञ्च ए ओ ऐ ए ओ इति त्रयः, ए अ ए ओ इति त्रयः इति एतेषां संज्ञा भवति गुणः इति। अत्रापि इदम् अवधेयं यत् गुणः इति संज्ञा वर्तते। अ ए ओ इति संज्ञिनः सन्ति। एते अपि शब्दाः, संज्ञा तु शब्दः एव, तस्मात् इयं संज्ञा शब्दसंज्ञा। अत्र वृद्धिरादैच् एवञ्च अदेङ् गुणः इति अत्र इदमेकम् अवधेयं भवति यत् वृद्धिः इति आ ऐ औ इति त्रयाणां समुदायस्य संज्ञा नास्ति। क्वचित् एकः अपि आकारः अस्ति चेदपि वृद्धिः अस्ति, एकः एव ऐ अस्ति चेत् वृद्धिः अस्ति। सवर्णः वृद्धिसंज्ञकः भवति। तद्वदत्र क्वचित् आ ऐ आ ए अ ए ओ इति समुदायः अस्ति चेदेव गुणः इति संज्ञा एव नास्ति। किं तर्हि क्वापि एकः ह्रस्वः अकारः दृश्यते तर्हि तस्य गुणः इति संज्ञा। अत्रापि कदाचित् स्वरूपतः विद्यमानः अथवा प्रक्रियया आगतः वर्णः इति भागद्वयं भवति। यथा भू इति धातुः अस्ति, परन्तु प्रक्रियया तस्य किं भवति, भवति इति एवं रूपं भवति। अत्र भकारात् परम् एकः अकारः अस्ति। अयं तद्वत् अत्र अत्र अयं यः अकारः अस्ति सः तु वस्तुतः भू इति धातौ मूले नास्ति।
परन्तु भू इति धातोः सर्वप्रथमं भो इति परिणामः भवति। तत्र एचो यवायावः इत्यनेन भव इति आदेशः भवति, भव इति जायते। तस्मात् अत्र अव इति आगतमस्ति। तर्हि वस्तुतः भू इति धातोः परिणामः जातः, ततः परम् अयम् अ इति वर्णः आगतः। अयं यः वर्णः यः प्रक्रियया निष्पन्नः तस्यापि गुणः इति संज्ञा अस्ति, चिन्ता नास्ति। एवञ्च यदि क्वचित् यथा अत्र अयं यः शप् इति प्रत्ययः तत्र विहितः वर्तते, तस्य अ इत्येव शिष्यते, तर्हि अयं यः अकारः वर्तते सोऽपि गुणः इति तस्य संज्ञा वर्तते। क्वचित् क्वचित् गुणः कर्तव्यः इति उक्तम्, अर्थात् पूर्वं गुणसंज्ञकः वर्णः नास्ति। अधुना यथा क्वचिदपि यथा एव इति एकं स्थलं स्वीकुर्मः। एव इति अत्र वकारात् परम् एकः अकारः अस्ति, ततः परम् इति शब्दः आगतः। तर्हि अत्र अ इ इति अनयोः स्थाने अ, अ, तस्य तयोः मेलनं कृत्वा एकः एकारः क्रियते। तर्हि अत्र यः एकारः सः कथम् आगतः? द्वयोः मेलनेन आगतः, अयं प्रक्रियया आगतः। एवञ्च अत्र यत् सूत्रमस्ति तदस्ति आद्गुणः इति एकं सूत्रम्, अर्थात् अकारात् परं एते वर्णाः सन्ति चेत् अयम् अत्र गुणः कर्तव्यः। तर्हि अनेन सूत्रेण उक्तं यत् गुणः कर्तव्यः, अर्थात् द्वयोः वर्णयोः मेलनं कृतं चेत् तयोः स्थाने एकः गुणसंज्ञकः वर्णः स्थापनीयः। तर्हि गुणः इति पदम् उच्चार्य अयम् अत्र आनीतः वर्तते। तस्मात् अयम् अत्र गुणः इति पदप्रयोगात् आगतः। परन्तु यथा एव इति शब्दः वर्तते, अत्र गुणः इति पदादिकम् उच्चारितम् इति दर्शनस्य आवश्यकता नास्ति। तत्र तथा पदं नापि उच्चारितं चेदपि अयं गुणसंज्ञकः एव वर्तते। तर्हि क्वचित् साक्षात् पदम् उच्चार्य आनीतः अपि गुणसंज्ञकः, पदं नापि उच्चारितं तथापि स वर्णः गुणसंज्ञकः भवितुमर्हति। परन्तु गुणसंज्ञायाः प्रयोगः तदा एव कर्तव्यः यदा तदा तथा प्रयोजनमस्ति, अन्यथा प्रयोजनं विना संज्ञाकरणम् अथवा संज्ञाव्यवहारः नैव भवति इति अत्र बोद्धव्यम्। ततः परं सूत्रमायाति। भूवादयो धातवः। भूवादयो धातवः। अत्र सर्वादौ अस्माभिः किं कर्तव्यं चेत्, सर्वादौ अस्माभिः पदच्छेदः कर्तव्यः। भूवादयः धातवः इति। ततः परं समासादिकम् अस्ति चेत् तद्द्रष्टव्यम्, अनुवृत्तिः कर्तव्या इति एवम्। तस्मादत्र भू सर्वादौ भूः च वा च भूवौ इति एकः समासः। आदिः च आदिः च आदिः च आदिः च द्वौ स्तः, तस्मात् आदि इति द्विवचनं भवति। यथा रामः च कृष्णः च रामकृष्णौ, तद्वदत्र आदिः च आदिः च आदि इति एवं भवति। अत्रापि द्विवचनस्य तदेव कारणं, भू इति एकः शब्दः, वा इति एकः शब्दः, द्वौ स्तः, तस्मात् भूवौ इति इतरेतर द्वन्द्वसमासः वर्तते। एवञ्च अधुना भूवौ अत्र आदिशब्दः अपि निष्पन्नः, तस्मात् भूवौ आदि येषां ते भूवादयः। बहुवचनं जातं यतोहि भू येषाम् आदिः येषाम् आदि एतौ भवतः ते भूवादयः इति आगतम्। धातुः धातु इति शब्दः वर्तते, तस्य प्रथमा बहुवचनं धातवः। साधुः साधु साधवः, धातुः धातु धातवः इति प्रथमा बहुवचनं वर्तते। एवञ्च धातवः धातु इति संज्ञा वर्तते। भूवादयः
अधुना अत्र किम् इदं भूवादयः धातवः? सर्वदैव वक्ता वाक्यद्वारा कामपि क्रियां ज्ञापयितुम् इच्छति। वाक्यप्रयोगः कृतः, तस्य अर्थः कश्चित् वक्ता श्रोतारं प्रति तथा वाक्यं वक्ति यद्द्वारा श्रोता कामपि क्रियां गृह्णीयात् बुद्ध्यात्। तस्मात् क्रिया प्रकटनाय कश्चित् शब्दः व्यवहर्तव्यः भवति। क्रिया प्रकटनाय ये शब्दाः सन्ति तेषां समेषां मूलशब्दानां सङ्कलनं पाणिनिना कृतम्। एवञ्च ते सर्वेपि एकस्मिन् ग्रन्थे स्थापिताः। तस्य ग्रन्थस्य नाम वर्तते धातुपाठः। तस्मात् धातुपाठः इति ग्रन्थे ये शब्दाः पाणिनिना सङ्कलिताः सन्ति ते सर्वेपि क्रियावाचकाः सन्ति। क्रियावाचक तर धातुपाठे ये क्रियावाचकाः शब्दाः सङ्कलिताः सन्ति तत्र सर्वादौ भू इति शब्दः उल्लिखितः। ततः परम् एध इति एवं रूपेण अग्रे गत्वा कदाचित् वा इति एकः शब्दः सङ्गृहीतः वर्तते। ततः परम् अन्ये शब्दाः सन्ति। तर्हि अत्र धातुपाठ नामके ग्रन्थे सर्वप्रथमं भू इति शब्दः वर्तते, वा इति अग्रे गत्वा क्वचित् लिखितः वर्तते। तस्मात् भू इति अस्मात् शब्दात् आरभ्य अग्रे एका तालिका भू एध इति एवं रूपेण, वा इति शब्दम् आरभ्य अग्रे काचित् तालिका वर्तते। तर्हि भू इत्यपि आदौ वर्तते, वा इत्यपि आदौ वर्तते, अथवा भू इत्यपि आदिः वर्तते, वा इत्यपि आदिः वर्तते। तस्मात् अत्र आदिः, अयमपि आदिः, अयमपि आदिः, तस्मात् आदिद्वयं गृहीतम्। तस्मात् अत्र एवं रूपेण भू भू आदि यदि एकमेव स्वीकुर्मः तर्हि भू आदिः येषां ते भा ते वादयः इति भवेत्, वा आदिः येषां ते वादयः इति भवेत्। परन्तु अत्र द्वयोः मेलनं कृतं चेत् भू च वा, भूः च वा च भू भूवौ इति एवं रूपेण वस्तुतः अत्र एवं वक्तुम् इष्टमस्ति। तत्र तालिकाद्वयमस्ति। तालिकाद्वयस्य आवश्यकता अपि नासीत्। यदि भू इति आरभ्य अन्तं यावत् या तालिका वर्तते, यः शब्दसमूहः वर्तते, सः बोद्धव्यः इति। भू भूः आदिः येषां ते वादयः इति एकः एव समासः कृतः चेत् का समस्या? भूः आदिः येषां येषां ते वादयः इति एकः एव समासः भवति। परन्तु तेन भू इति एकः शब्दः अपि वर्तते, भू इति एकः धातुः अपि वर्तते। तेन जनाः तत्र भू इति शब्दः यः पाणिनिना गणपाठे पठितः वर्तते तत्र गत्वा चिन्तयेयुः यत् ततः आरभ्य ये शब्दाः सङ्गृहीताः सन्ति ते ग्राह्याः। तद्वारणाय पाणिनिना किं कृतं? वा इति शब्दः, वा गतिगन्धनयोः इति कश्चित् धातुः वर्तते, तस्यापि उल्लेखः कृतः। तेन जनानां तत्र गमनं वारितं भवति इति तत्र वस्तुतः तस्य फलं। तस्मात् भूवादयो धातवः। तर्हि अत्र भू एध इत्यादयः ये शब्दाः पाणिनिना धातुपाठे सङ्गृहीताः सन्ति तेषां धातुः इति संज्ञा अस्ति। अत्रापि धातुः इति शब्दसंज्ञा वर्तते। भूवादयः शब्दाः सन्ति एवञ्च धातुः इति संज्ञा। तर्हि शब्दानाम् इयं संज्ञा शब्दसंज्ञा। एवञ्च के धातवः इति चेत् ये क्रियावाचकाः धातुपाठे पठिताः सन्ति। तर्हि धातुपाठे पठिताः क्रियावाचकाः भूवादयः शब्दाः धातुसंज्ञकाः भवन्ति। अस्माकं यत् प्रकरणं तत् एवं धातुपाठे पठिताः क्रियावाचकाः शब्दाः धातुसंज्ञकाः भवन्ति इति एवं। तत्र इतः अपि अग्रे द्रष्टव्यमस्ति सूत्रादिकम्।
सनाद्यन्ता धातवः धातुसंज्ञा विधायकम् इदम् अपरं सूत्रं वर्तते। इदमपि सूत्रं धातुसंज्ञाम् एव विधत्ते विदधाति। सनाद्यन्ताः धातवः अत्र पदच्छेदः सर्वादौ पदच्छेदः सनाद्यन्ताः धातवः। सनाद्यन्ताः इति प्रथमा बहुवचनं धातवः इति प्रथमा बहुवचनं सन तत्र सर्वादौ के अत्र समासादिकं वयं पश्यामः। सनाद्यन्ताः सनादि अन्ताः इत्येवं रूपेण अत्र किञ्चित् दृश्यते। किमिदं सनादि सन् आदि